कौसल्या सुप्रजा राम पूर्वा सन्ध्या प्रवर्तते उत्तिष्ठ नरशार्दूल कर्तव्यं दैवमान्निकम् इति एषः श्लोकः। वस्तुतः सुप्रभातस्तोत्रे वयं पश्यामः एतं श्लोकं, तथापि एषः श्लोकः रामायणात् स्वीकृतः। तत्र अयं कस्मिन् प्रसङ्गे अस्ति एषः श्लोकः इत्युक्ते, यदा रामलक्ष्मणौ विश्वामित्रेण सह वनं गच्छतः राक्षससंहारार्थं, तदा तत्र प्रथमदिने वने सञ्चारं कृत्वा सर्वे श्रान्ताः, विशेषरूपेण रामलक्ष्मणौ, तौ इतोपि बालौ तदानीम् अतीव श्रान्तौ आस्तां, निद्रा कृता ताभ्यां। प्रातः तत्र सन्ध्याकाले सन्ध्यावन्दनं कर्तव्यं, तदर्थं विश्वामित्रः रामं लक्ष्मणं च उत्थापयति। तत्र रामम्